धर्मगुब्धर्मगृद्धर्मी सरसक्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपः सोमः भुर्जुत्पुरुषत्तमः विनियोजय सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिसयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्यः कृतघ्नो मेधिनीपतिः त्रिपद्रस्त्रिदशाध्यक्षः महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुशेषणकनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दिविस्पृः सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामा निर्वाणं भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठाशान्तिपरायणं शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलयसयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधर श्रीकरश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसुतानन्तो निर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्न सर्वतश्चक्षु रणेश शाश्वतस्थिरः भूषयो भूषणो भूति विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरा सौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिवा हरिः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशवपुर्विष्णु वीरोऽनन्तो धनुञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्ञ महायज्ञो महाहविः स्तव्यप्रियस्तोत्रं सुतस्तोत्रारणप्रियः पूर्णः पूर्णयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः।